ओम श्री गणेशाय नमः। पद्म पुराणांतर्गतम् आदित्य हृदय स्तोत्रम् विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः अनुष्टुप छंदः श्री सूर्य नारायणो देवता हरितहय रथम दिवाकरम गृणिरिति बीजम। नमो भगवते जितवैश्वानर जात वेदसे नमः इति शक्तिः। अंशुमान इति कीलकम् अग्निकर्म इति मंत्रः। मम सर्व रोग निवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। अरकं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं। नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कंठे स्कंधयोस्तिग्मतेजसं। बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे। हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले। कट्यां तु विन्यसेत् ध्वंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः। पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वांगेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो। भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ। सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे। अज्ञाया हि वीतये त्वं नमस्ते ज्योतिषाम्पते। शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां। विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः। सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने। जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे। नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं। तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां। सुरवरमभिवन्दे सुन्दरं विश्वरूपं। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात्कारुण्यभावेन रक्षस्व परमेश्वर। श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु। अरकं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं। नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कंठे स्कंधयोस्तिग्मतेजसं।
बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात्कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अरकं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरम् नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् परजन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः
स्वर्णवर्ण प्रभाभिः विश्वाकाशावकाशो ग्रहगण सहितो भाति यश्चोदयाद्रौ सर्वानंद प्रदाता हरिहर नमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तोभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर नमोस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहर नमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय
भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं। अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु। अर्कं तु मूर्ध्नि विन्यस्य, ललाटे तु रविं न्यसेत्। विन्यसेत्करयोः सूर्यं, कर्णयोश्च दिवाकरं। नासिकायां न्यसेत् भानुं, मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं। बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते, त्वष्टारं वामतः करे। हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले। कट्यां तु विन्यसेत् ध्वंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः। पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम्। भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो। भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ। सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे। अज्ञाया हि वीतये त्वं नमस्ते ज्योतिषाम्पते। षण्णो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते। धवलाम्भोरूहणं डाकिनीं श्यामलप्रभां। विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः। सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने। जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे। नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं। अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु। अर्कं तु मूर्ध्नि विन्यस्य, ललाटे तु रविं न्यसेत्। विन्यसेत्करयोः सूर्यं, कर्णयोश्च दिवाकरं। नासिकायां न्यसेत् भानुं, मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं। बाह्वोस्तु पूषणं चैव
मित्रं वैपृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे, हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले, कट्यां तु विन्यसेत् ध्वंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्यां सवितारं तु जङ्घयोः, पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम्। भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो, भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ, सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे, अज्ञाह्या हि वीतये त्वं नमस्ते ज्योतिषाम्पते। शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तुते। धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां, विश्वदीपानमस्तुभ्यं नमस्ते जगदात्मने। पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः, सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने, जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे, नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं, तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां। सुरवरमभिवन्दे सुन्दरं विश्वरूपम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम, तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं, नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं, बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे, हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। स्तनभारं महातेजा आदित्यमुदरे न्यसेत्। पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले, कट्यां तु विन्यसेध्वंसं रुद्रमूर्वो विन्यसेत्। जाह्नोस्तु गोपतिं न्यस्यां सवितारं तु जङ्घयोः, पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं। सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्। बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम्। भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो, भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः।
विश्वाकाशावकाशो ग्रहगण सहितो भाति यश्चोदयाद्रौ सर्वानंद प्रदाता हरिहर नमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाया हिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर नमोस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरम् नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाया हिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः
उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री पद्म पुराणे श्री कृष्णार्जुने संवादे आदित्य हृदय स्तोत्रम् श्री सूर्यार्पणमस्तु। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः। सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रम् श्रीसूर्यार्पणमस्तु। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत्
वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसे पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसे ध्वंसं रुद्रमूर्वो विन्यसे जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसे बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसे एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत्करयोः सूर्यं कर्णयोश्च दिवाकरम् नासिकायां न्यसेद् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसे पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसे ध्वंसं रुद्रमूर्वो विन्यसे जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसे बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसे एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो
भाति यश्चोदयाद्रौ सर्वानंद प्रदाता हरिहर नमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तोभ्यं मेषतोर्यस्वरूपिणे अज्ञायाहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर नमोस्तुते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत्करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेत् ध्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञायाहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तुते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं
భాస్కరం పదమహస్తం సకల భువన రతనం రత్న రత్నాభిధేయం తిమిర కరిమృగేంద్రం బోధకం పద్మినీనాం సురవరమభివందే సుందరం విశ్వరూపం అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్షస్వ పరమేశ్వర శ్రీ పద్మ పురాణే శ్రీ కృష్ణార్జునే సంవాదే ఆదిత్య హృదయ స్తోత్రం శ్రీ సూర్యార్పణమస్తు అరకం తు మూర్ధ్ని విన్యస్య లలాటే తు రవిం న్యసేత్ విన్యసేత్ కరయః సూర్యం కర్ణయోశ్చ దివాకరం నాసికాయాం న్యసేద్ భానుం ముఖే వై భాస్కరం న్యసేత్ పరజన్యమోష్ఠయోశ్చైవ తీక్ష్ణం జిహ్వాంతరే న్యసేత్ సువర్ణరేతసం కంఠే స్కంధయోస్తిగ్మతేజసం బాహ్వోస్తు పూషణం చైవ మిత్రం వై పృష్ఠతో న్యసేత్ వరుణం దక్షిణే హస్తే త్వష్టారం వామతః కరే హస్తావుష్ణకరః పాతు హృదయం పాతు భానుమాన్ స్తనభారం మహాతేజ ఆదిత్యముదరే న్యసేత్ పృష్ఠే త్వరఘమణం విద్యా దాదిత్యం నాభిమండలే కట్యాం తు విన్యసేద్వంసం రుద్రమూర్వో విన్యసేత్ జాహ్నోస్తు గోపతిం న్యస్య సవితారం తు జంఘయోః పాదయోస్తు వివస్వంతం గుల్ఫయోశ్చ ప్రభాకరం సర్వాంగేషు సహస్రాంశు దిగ్విదిక్షు భగం న్యసేత్ బాహ్యతస్తూతమోగ్నంసం భగమభ్యంతరే న్యసేత్ ఏష ఆదిత్య విన్యాసో దేవానామపి దుర్లభ అథ ధ్యానం భాష్వదరత్నాఢ్యమౌళిః స్ఫురదధర రుచ రంచితశ్చారుకేశో భాస్వాన్యో దివ్యతేజాః కరకమలయుతః స్వర్ణవర్ణః ప్రభాభిః విశ్వాకాశావకాశో గ్రహగణసహితో భాతి యశ్చోదయాద్రౌ సర్వానందప్రదాతా హరిహరనమితః పాతు మాం విశ్వచక్షుః అగ్నిమీలే నమస్తుభ్యం మీషత్తూర్యస్వరూపిణే అజ్ఞాహ్యాహివీతయే త్వం నమస్తే జ్యోతిషాంపతే షన్నో దేవో నమస్తుభ్యం జగచ్చక్షుర నమోస్తుతే ధవలాంభోరుహణం డాకినీం శ్యామలప్రభాం విశ్వదీపా నమస్తుభ్యం నమస్తే జగదాత్మనే పదమాసన పద్మకరః పద్మగర్భ సమద్యుతిః సప్తాశ్వరథ సంయుక్తో ద్విభుజో భాస్కరో రవిః ఆదిత్యస్య నమస్కారం యే కురువంతి దినే దినే జనమాంతర సహస్రేషు దారిద్ర్యం నోపజాయతే నమో ధర్మ విపాకాయ నమః సుకృత సాక్షిణే నమః ప్రత్యక్ష దేవాయ భాస్కరాయ నమో నమః ఉదయగిరిముపేతం భాస్కరం పదమహస్తం సకల భువన రతనం రత్న రత్నాభిధేయం తిమిర కరిమృగేంద్రం బోధకం పద్మినీనాం సురవరమభివందే సుందరం విశ్వరూపం అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్షస్వ పరమేశ్వర శ్రీ పద్మ పురాణే శ్రీ కృష్ణార్జునే సంవాదే ఆదిత్య హృదయ స్తోత్రం శ్రీ సూర్యార్పణమస్తు అరకం తు మూర్ధ్ని విన్యస్య లలాటే తు రవిం న్యసేత్ విన్యసేత్ కరయః సూర్యం కర్ణయోశ్చ దివాకరం నాసికాయాం న్యసేద్ భానుం ముఖే వై భాస్కరం న్యసేత్ పరజన్యమోష్ఠయోశ్చైవ తీక్ష్ణం జిహ్వాంతరే న్యసేత్ సువర్ణరేతసం కంఠే స్కంధయోస్తిగ్మతేజసం బాహ్వోస్తు పూషణం చైవ మిత్రం వై పృష్ఠతో న్యసేత్ వరుణం దక్షిణే హస్తే
त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसे पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसे ध्वंसं रुद्रमूर्वो विन्यसे जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसे बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसे एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते षण्णो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसे पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसे ध्वंसं रुद्रमूर्वो विन्यसे जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसे बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसे एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो
भाति यश्चोदयाद्रौ सर्वानंद प्रदाता हरिहर नमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञायाहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर नमोस्तुते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरम् नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञायाहिवीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तुते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपा नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्त्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं
भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री पद्म पुराणे श्री कृष्णार्जुने संवादे आदित्य हृदय स्तोत्रम् श्री सूर्यार्पणमस्तु। अरकं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ। अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्याहिवीतये त्वं नमस्ते ज्योतिषाम्पते षण्णो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपानमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरतनं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। श्री पद्म पुराणे श्री कृष्णार्जुने संवादे आदित्य हृदय स्तोत्रम् श्री सूर्यार्पणमस्तु। अरकं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वैभास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वैपृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते
त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसे पृष्ठे त्वरघमणं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसे ध्वंसं रुद्रमूर्वो विन्यसे जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगम्यसे बाह्यतस्तूतमोघ्नंसं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभ अथ ध्यानम् भाष्वदरत्नाढ्यमौलिः स्फुरदधर रुचा रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहगणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अग्निमीले नमस्तुभ्यं मेषतोर्यस्वरूपिणे अज्ञाह्या हि वीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुरनमोऽस्तु ते धवलाम्भोरोहणं डाकिनीं श्यामलप्रभां विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथसंयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जनमान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपं अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर श्रीपद्मपुराणे श्रीकृष्णार्जुने संवादे आदित्यहृदयस्तोत्रं श्रीसूर्यार्पणमस्तु।